व्याख्यामुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुहृत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। स्वरूपाणाम् एकशेषैक विभक्तौ इति सूत्रस्य व्याख्यानं चलति। साम्प्रतम् अत्र जातिपक्षः व्यक्तिपक्षो वा वर्तते, अर्थात् जातौ शक्तिः व्यक्तौ वा शक्तिः जातिविशिष्ट व्यक्तौ वा शक्तिः इति पक्षाः उत्थापिताः सन्ति। तत्र पक्षद्वयमादाय महाभाष्यकारस्य पतञ्जलेः विचारः प्रचलति। जातौ वा पदार्थः जातिर्वा पदार्थः व्यक्तिर्वा पदार्थः इति। जातिपदार्थे स्वरूपाणाम् एकशेषे विभक्तौ इति सूत्रस्य आवश्यकता न भवति, व्यक्तिपदार्थे भवति। ये व्यक्तिवादिनः ये स्वरूपाणाम् एकशेषे विभक्तौ इति सूत्रं स्वीकुर्वन्ति तेषां सिद्धान्तः वर्तते यत् सर्वोऽपि व्यवहारः व्यक्तौ एव भवति इति कृत्वा जातिपक्षे व्यक्तेः ग्रहणम् एव भवति तदाश्रयत्वेन। अपि च एकः दोषः अत्र दत्तः, जातौ पदार्थे तत्सर्वत्र एकवचनमेव स्यात्। जातेः एकत्वात् फलतः तत्र वृक्षौ इति वृक्षाः इति यत्र द्विवचनस्य प्रयोगः बहुवचनस्य प्रयोगः सः प्रयोगः कथं स्यात्? सः प्रयोगः तु जात्याश्रयत्वेन व्यक्तिमादाय भवितुमर्हति इति कृत्वा व्यक्तिपक्षः जातिपक्षवादिनः अपि स्वीकरणीयः एव। यदा व्यक्तिपक्षः स्वीक्रियते तदा एकशेषविधानाय स्वरूपाण एकशेष एक विभक्त सूत्रम् आवश्यकम्। अत्र एतस्मिन् विषये वार्तिककारः कथयति, चोदनायां चैकस्योपाधिवृत्तेः। चोदना नाम विधिवाक्यम्। एतस्य नाम प्रेरकवाक्यं प्रेरणावाक्यं वा इत्यपि कथ्यते। अयं शब्दः मीमांसायां विशेषरूपेण उच्यते। चुदप्रेरणे इति धातुः चोदना प्रेरणा, चोदनायां प्रेरणावद् विधिवाक्यप्रयोगे इत्यर्थः। तत्र एकस्य उपाधिवृत्तेः मन्यामहे आकृतिः अभिधीयते। तत्र एकस्य उपाधिवृत्तेः तथा सामान्यतया तत्र एकस्यैव उपाधिना तत्र तस्य आश्रयः भवति, उपाधिना तत्र आश्रयः क्रियते एकस्यैव कृते, तेन ज्ञायते आकृतिः पदार्थः। यथा आग्नेयम् अष्टाकपालं निर्वपेत इति वाक्यं वर्तते श्रौत संप्रदाये। यदा तत्र पुरोडासस्य आहुतिर्भवति तत्र कपालेषु एव तत्र पाकः भवति, तेन पुरोडासानां निर्माणं भवति। तो अग्निम उद्देश्य यन्निर्मीयते तत् आग्नेयम्। तो आग्नेयम् अष्टाकपालं निर्वपेत
इति वाक्यं वर्तते। तत्र एकं निरूप्य द्वितीयः तृतीयश्च निरूप्यते। अष्टाकपालं निर्वपेत् इति विषये तत्र क्रमशः अष्टानां कपालानां तत्र अधिश्रयणं भवति, मन्त्राणाम् उच्चारणं भवति, तेषां क्रमशः पाकादि क्रियते। तेन तत्र निर्मितः यः पुरोडाशः तस्य हवनादिकर्म क्रियते। तत्र अत्र एकं निरूप्य द्वितीयः तृतीयः निरूप्यते। यदि च द्रव्यं पदार्थः स्यात् एकं निरूप्य द्वितीयस्य तृतीयस्य निर्वपणं न प्रकल्प्यते। अत्र जातिः पदार्थः वर्तते, तदा एकं निरूप्य द्वितीयः तृतीयः निरूप्यते। एकस्य निरूपणे कृते से द्वितीयः तृतीयः सर्वेषां निरूपणं स्वतः भवति। तत्र कपालानाम् अधिश्रयणं विधाय तत्र मन्त्रस्य पाठः भवति। जातौ पदार्थ तत्र आकृतिः पदार्थः इति मत्वा एकेनैव तत्र मन्त्रेण समेषां तत्र मन्त्रविधानं भवति। तत्र चेत् द्रव्यं पदार्थः स्यात् तदा एकं निरूप्य द्वितीयस्य तृतीयस्य निर्वपणं तत्र न भवितुमर्हति। अर्थात् प्रत्येकं निरूपणं तत्र आवश्यकं भवति। अतः आकृतिः पदार्थः इति मन्यते श्रौत संप्रदाय रीत्यापि इति समाधानम् एतस्य विहितं वर्तते। एतस्य व्याख्यानं विदधन् कैयटः वदति, एवं भाष्यकारेण पक्षयोः साम्यं दर्शितं। वाक्यकारस्तु जातिपक्षाश्रयणस्य प्रयोजनानि समुच्चयेन आचष्टे चोदनायां चैकस्येति। अर्थात् सामान्यस्य आग्नेयादेः, अत्र आग्नेय इत्यनेन समेषां तत्र ग्रहणं भवति आकृतिपक्षः जातिपक्षमादाय। अत्र यः शब्दः अत्र उक्तः वर्तते एकस्य उपाधिवृत्तेः। उपाधिवृत्ते इत्यस्य किं तात्पर्यम्? अत्र अष्टाकपालत्वादिः एव उपाधिः वर्तते। तस्य वृत्तिः अत्र प्रवृत्तिर्वर्तते। एकस्यैव उपाधिवृत्तेः तत्र उपाधिः प्रवृत्तिर्भवति। अर्थात् यदि आग्नेयादि शब्देन तत्र जातिः कथ्यते तदा तेन अशेषद्रव्याणाम् आक्षेपात् प्रतिद्रव्यं तत्र अष्टाकपालत्वस्य उपाधिः तत्र स्वीक्रियते। यदा द्रव्यं पदार्थः अर्थात् व्यक्तिः पदार्थः अयं पक्षः, तदा एकेनैव यजमानेन एककालावच्छेदेन एकवारमेव अष्टाकपालः पुरोडाशः निरूप्येत। नान्येन नापि अन्यत् समाद्धेतोः अत्र जातिपक्षः स्वीकरणीयः इति कैयटोऽपि तथैव सम्पादितवान्। एतस्मिन् विषये आक्षेपः भवति, कः पुनः एतयोः जातिचोदनयोर्विशेषः? अर्थात् भवतः यत् उदाहरणं यदत्र दत्तं तत्र अत्र स्वरूपद्वयम् आयाति। एकः जातिपक्षः, अपरः अत्र प्रेरणावाक्यं यत् वर्तते आग्नेयष्टकपालं निर्वपेत् इत्यादि। अत्र गौरनुबन्ध्या अजोग्निशोमीयः इति वाक्यं वर्तते, यत्र व्यक्तिपक्षमादाय विचारः भवति।
अपि च अपरः पक्षः आग्नेयमष्टाकपालं निर्वपेत् इति आकृतिं पदार्थं मत्वा अयं विचारः भवति। यदा जाति पक्षमादाय अपि चोदनावाक्यं, व्यक्ति पक्षमादाय अपि चोदनावाक्यं, एतयोः जातिचोदनयोः कः विशेषः इति आक्षेपः भवति व्यक्तिवादिनः। अत्रोच्यते एका निर्वृत्तेन अपरा निवर्त्येन इति समाधानमत्र दत्तं। किं तात्पर्यं? यतोहि केवलम् एतेन तस्य प्रश्नस्य उत्तरं स्पष्टं न भवति। उच्यते तावत्। अर्थात् गौरनुबन्ध्यः अग्निशोमीयः इति यद्वाक्यं वर्तते, अत्र निष्पन्नः यः पशुः यागसाधनाय उपादीयते तत्र एकस्य ग्रहणं भवति। गौरनुबन्ध्यः अजः अग्निशोमीयः इति रूपेण। अष्टाकपालानां यत् कथनं वर्तते, आग्नेयमष्टाकपालं निर्वपेत्, तस्य निर्वर्त्येन अत्र विचारः। निर्वर्त्येन इत्यस्य किं तात्पर्यम्? आग्नेय अष्टाकपालः अत्र विधानाय तेषां तत्र उपयोगः भवति। यथा गौः तत्र चोदनायाः पूर्वं निष्पन्नः, तथैव अष्टाकपालः चोदनायाः पूर्वं निष्पन्नः न भवति। निर्वृत्ते सति तत्र तस्य उपयोगः क्रियते यागादिषु। तत्र निर्वृत्ते भेदाग्रहणात् द्रव्यान्तरेऽपि प्रवृत्तिः स्यात्, न तु निवर्त्ये सादृश्यग्रहणात् इति इत्यर्थं। तत्र जातीयः आश्रयणीयः जातिपक्षः एव ज्यायान् वर्तते इति एतादृशः विचारः अत्र भवति। जातिपक्षमादायैव अयोनित्यादि सूत्रभाष्येऽपि विचारितं रूपसामान्याद्वा सिद्धम्। तत्र निष्पन्ने इदम् अविधेयम् इत्यादि तत्र विचारः जातः। अतः अत्र जातिपक्षः एव ज्यायान् इति जातिपक्षवादिनः कथनं वर्तते। यत्र व्यक्तेर्बोधः आवश्यकः भवति तत्र जातिः तत्र जातेः आश्रयत्वेन व्यक्तेः ग्रहणं भवति। अतएव मीमांसकाः जातिवादिनः लाघवात् जातौ शक्तिं ते स्वीकुर्वन्ति। यथा गौः इति गोपदार्थस्य तद अवयव संस्थान विशेषे शक्तिः वर्तते। तत्र भवतु कापि गौः सर्वत्र गोत्वबुद्धिः प्रवर्तते इति कृत्वा तादृशः व्यवहारः वर्तते। तदाश्रयत्वेन व्यक्तेरपि बोधः जायते। किन्तु शक्तिः शब्दस्य जातौ विवर्तते इति पक्षमादाय अयं सर्वोपि विचारः समागतः। किन्तु अनेकेपि पूर्वाचार्यः भूताः ये व्यक्ति शक्तिवादिनः सन्ति, व्यक्तौ शक्ति। अत्र एतस्मिन् विषये पाणिनेः, आचार्य पाणिनेः मातुलः संग्रह ग्रंथकर्ता आचार्यो व्याडिः किं वदति सः? द्रव्याभिधानं व्याडिः इति वदति। द्रव्यं पदार्थः इति व्याडेः कथनं वर्तते।
द्रव्यम द्रव्याभिधानम व्याधि आचार्यो न्याय्यम मन्यते द्रव्यम अभिधीयते। तो द्रव्याभिधानम यतो ही जातेः वृत्ति परिकल्पने तत्र कार्यं न भवितुमर्हति। जातेः वृत्ति विरूपाक्षमत्वेन अभावं मन्यमानः व्याटिः द्रव्यम् एव शब्देन अविधीयते इति मन्यते। कारणं किमस्ति? जातिः तावत् द्रव्येषु व्यासज्यवृत्ति धर्म रीत्या न तिष्ठति। व्यासज्यवृत्ति धर्म इत्यस्य किं तात्पर्यम्? अपेक्षा बुद्धि विषयत्वेन। यथा द्वित्वादौ तत्र अपेक्षा बुद्धि भवति। अयमेकः इति इमौ द्वौ, अयमेकः इति त्रयः एवं रूपा अपेक्षा बुद्धि भवति। एवं जात्या तत्र अपेक्षा बुद्धिर्न भवति। तत्र व्यक्तेः लाभाय चेत् जातिर्द्रव्येषु व्यासज्यवृत्ति धर्मेण स्यात् तदा एकस्याः व्यक्तेः नाशे सति सर्वत्र तत्र नाशः स्यात्। यथा अपेक्षा बुद्धि नाशे तत्र द्वित्व बुद्धि बहुत्व बुद्धिर्न भवति। तत्र द्वित्व संख्या बोधे बहुत्व संख्या बोधे अपेक्षा बुद्धि कारणं भवति। तथैव अत्रापि स्यात्। एकस्याः व्यक्तेः नष्टे सति तत्र जातिरपि अभावः स्यात्, तस्य प्रतीतिर्न स्यात्। एवमपि गां लभेत् इत्यादि वाक्येषु प्रेरणावाक्येषु जातिः पदार्थः चेत् तो सर्वद्रव्यस्य आलम्भापत्तिः स्यात्। एवं तत्र चेत् प्रत्येक समाप्तौ चेत् तर्हि द्रव्यांतरे तस्य अलम्भापत्तिः स्यात्। तत्रापि सत्त्वे एकाकृतिः चेदुच्यते तदा प्रतिज्ञाहानिः। एका एव आकृतिः उच्यते। फलतः अत्र तत्तत्संस्थानाद्युपलक्षित अधिष्ठान चैतन्यम् एव द्रव्यम् तत्र न अनन्त्य व्यभिचारः। यतो हि तत्तज्जाति विशिष्ट व्यक्तेरेव ग्रहणं भवति इति कृत्वा अनंत शक्ति परिकल्पनस्य अवकाशः न भवति। फलतः व्याडिमतेन अत्र द्रव्यम् एव तत्र शक्यः भवति। अर्थात् शब्दस्य द्रव्ये शक्ति व्यक्तौ शक्ति वर्तते इति व्याडेः कथनं भवति। तत्र एतस्मिन् विषये न्यायभाष्येऽपि विचारितं वर्तते। तत्र भाष्यग्रन्थः भवति द्रव्यं व्यक्तिरिति नार्थान्तरम्। व्यक्तिलक्षणं तत्र आचार्य गौतमेन कथितं। व्यक्तिः गुणविशेषाश्रयो मूर्तिः। व्यक्तिः गुणविशेषाश्रयो मूर्तिः। मूर्त पदार्थ एव मूर्तिः। वात्स्यायनः एतस्य व्याख्यानं विदधाति। व्यक्तिपदार्थः व्यज्यते अभी तत्र ज्ञायते इति व्यक्तिः अर्थात इंद्रिय ग्राह्यः। तो इति यस्य ग्रहणम् इंद्रियैः क्रियते तदेव प्रतीयते। फलतः द्रव्यं पदार्थः इति मत् परिज्ञाने
तत्र सर्वं द्रव्य व्यक्ति तत्र न गृह्यते, यस्य ज्ञानं क्रियते सैव गृह्यते। यह गुण विशेषाणां स्पर्शान्तानां गुरुत्व घनत्व द्रवत्व संस्काराणाम् अव्यापिनः परिमाणाश्रयः यथा संभवात्, अर्थात यस्य यस्य ग्रहणं कर्तुं शक्यते तद्रीत्या तद्द्रव्यं मूर्तिः मूर्तिना मूर्छितावयवत्वात् अनेक संस्थानयुक्तत्वात् अवयव संस्थानयुक्तत्वात् सा मूर्तिः द्रव्यं स एव शक्त्याश्रयः। एवं रूपेण तत्र विचारः न्याय शास्त्रकारेण गौतमेन तत्सूत्र भाष्यकर्त्रा वात्स्यायनेन च तत्र व्यक्तिपक्षः समादृतः भवति। व्यक्तिपक्षे तत्र अपरोपि एकः लाभः कः वात्स्यायनः तथा च लिङ्गवचनसिद्धिः। लिङ्गस्यापि सिद्धिर्भवति वचनस्यापि सिद्धिर्भवति। एवं च कृत्वा लिङ्गवचनानि सिद्धानि भवन्ति। ब्राह्मणी ब्राह्मणः ब्राह्मणौ ब्राह्मणाः, इयं ब्राह्मणत्व जाति विशिष्टा स्त्री ब्राह्मणी, ब्राह्मणः ब्राह्मणौ ब्राह्मण, अत्र लिङ्गस्य ज्ञानात् ब्राह्मणी इति भवति। एकत्व विवक्षायां ब्राह्मणः, द्वितीयविवक्षायां ब्राह्मणौ, बहुविवक्षायां ब्राह्मणः। एतत् सर्वं व्यक्तिपक्षे एव सम्भवम्, जातिपक्षे तथा सम्भवं नास्ति। तत्र जात्या तु ब्राह्मणत्व जाति विशिष्टत्वं ब्राह्मणत्वं ब्राह्मण्यामपि वर्तते, ब्राह्मणे वर्तते, एकस्मिन् ब्राह्मणे वर्तते, द्वयोः ब्राह्मणयोः अपि वर्तते, बहुषु ब्राह्मणेषु वर्तते। तत्र जातौ लिङ्गस्य वचनस्य तत्र आवश्यकता न भवति, सर्वत्र एकस्वरूपस्य तत्र सर्वत्र सत्त्वात्। फलतः व्यक्तिः पदार्थः इत्येव स्वीकरणीयः। एतस्मिन् विषये अपरोपि विचारः भवति। चोदनासु च तस्यारम्भात्, चोदनासु च तस्यारम्भान् मन्याभये द्रव्यम् अभिधीयते। यदा तत्र विधिवाक्यं जातिपक्षमादाय आग्नेयमष्टाकपालं निर्वपेत् इति वाक्यं वर्तते, तथैव विधिवाक्यं व्यक्तिपक्षेऽपि वर्तते। गौरनुबन्ध्यः अजोऽग्निशोमीयः। अत्र एतस्य वाक्यस्य विचारः मीमांसायां श्रौतशास्त्रे वा तत्र जातिपक्षमादाय न भवितुमर्हति। यतोहि अत्र गौः इत्यनेन एकवचनं तत्र वर्तते। अजः अग्निशोमीयः, अत्रापि एकः एव अजः तत्र, अजत्वजाति विशिष्टाः सर्वेपि अजः तत्र गृह्यन्ते। असम्भवादपि नहि सर्वेषां गवां तत्र अनुबन्धनं यागविशेषे सम्भवम्, न च सर्वेषाम् अजत्वजाति विशिष्टानां तत्र अग्निशोमीयत्वेन तेषां ग्रहणं सम्भवं भवति। तत्र दोषः, यतोहि अत्र एकस्याः गौः अनुबन्धनेन एकेन अग्निशोमीयेन अजेनैव अजैव तत्र अपूर्वोत्पत्तिः भवितुमर्हति। बहूनां प्रयोगेन भवितुमर्हति इति कृत्वा अत्र व्यक्तिपक्षः एव ज्यायान् वर्तते। अपि च
आकृति पदार्थ यदा भवति तदा यत्र विधिवाक्यं यत्र जात्या तत्र तद्वाक्यं प्रवृत्तं भवेत् तत्रापि यत् कार्यं भवति तत् व्यक्तिमादाय प्रवर्तते। अतएव भाष्यकारः प्रतिदिनं आकृतौ चोदितायां द्रव्ये आरंभण आलंबन प्रोक्षण विशसनादीनि क्रियन्ते। आकृतौ पदार्थे तत्र द्रव्ये एव आरंभणम् आलंबनम् मोक्षणम् विशसनम् एवं भूताः याः क्रियाः ताः सर्वाः तत्र द्रव्ये एव क्रियन्ते न तु जातो संभवमेन तत्र आकृतेः आरम्भणं न भवितुमर्हति आलम्बनं न भवितुमर्हति तदम् अमूर्तत्वात्। जातिः अमूर्त पदार्थः न तु मूर्त पदार्थः। आरम्भणादि क्रियाः मूर्त पदार्थौ क्रियन्ते न तु अमूर्त पदार्थ। जातिः अमूर्त पदार्थः तस्य स्वरूपं नास्ति धर्मरूपत्वात्। आकृतिः आकृतिवादपक्षे तो शब्देन आकृतिः उच्यते द्रव्ये तु कार्यं प्रवर्तते। अत्र तत्र वैरूप्यं स्यात् यतो हि यादृशं विधिवाक्यं तादृशं कार्यं क्रियते। एवं नास्ति विधिवाक्यं भिन्नं स्यात् क्रियमाणं कार्यं भिन्नं स्यात्। अतएव कैयटः कथयति न हि अन्यचोदना अन्यस्य कार्ये क्रियमाणे यथोक्तं कृतं भवति। अर्थात यमुद्दिश्य तादृशं विधिवाक्यं प्रवृत्तं वर्तते तद्रीत्यैव तत्र कार्यं क्रियते भिन्नता न भवति। फलतः द्रव्यमेव शब्देन उच्यते इति तत्र स्वीकरणीयम्। यदा इत्थं स्वीक्रियते तदा न काचित् हानिः। तस्य द्रव्यस्य आरम्भणक्रिया आलम्बनक्रिया मोक्षणक्रिया विशसनक्रिया सर्वाः क्रियाः तत्र सम्भवाः भवितुमर्हन्ति। ताश्च क्रियन्ते तस्मिन् यागे विशेषे। अत्र अपरोपि विचारः भवति न चैकम् अनेकाधिकरणस्थं युगपत् इति वार्तिककारस्य कथनं वर्तते। किं तात्पर्यम् एतस्य? भाष्यकारः प्रतिपादयति न खल्वपि एकम् अनेकाधिकरणस्थं युगपद् उपलभ्यते। एकं वस्तु अनेकाधिकरणस्थं विविधाधिकारणस्थं एक कालावच्छेदेन नैव लब्धुं शक्यते। यथा नहि एकः देवदत्तः युगपत् सृघने भवति मथुरायां च। एकः एव देवदत्तः एकस्मिन्नेव काले तत्र सृघदेशे मथुरादेशे च न भवितुमर्हति। सृघने भवितुमर्हति अथवा मथुरायां भवितुमर्हति। उभयत्र न भवितुमर्हति। तो एवं अत्रापि ज्ञायते यत् अत्रापि तथैव अत्र अनेक द्रव्यता एका जातिः यदा इत्थं स्वीक्रियते तदा तु अत्र अनेक द्रव्य गता एका जातिः अत्र इत्थं न स्वीकर्तुं शक्यते। यतो हि भवतः पक्षः भिन्नः वर्तते। अत्र अनिष्टापत्तिरपि दत्ता वर्तते व्यक्तिवाद पक्षे जातिवादी पक्षे। विनाशे प्रादुर्भावे च सर्वं तथा स्यात्।
किम विनश्येच्च प्रादुष्याच्च। अत्र ये जाति पक्षश्चेत् यदा कश्चन एकः श्वः मृतः तर्हि अभिव्यञ्जकस्य जाति अभिव्यञ्जकः कः भवति द्रव्यम्। तो अभिव्यञ्जक विनाशे जाते सति जातेः तिरोभावात् तत्र अन्यस्मिन् पिंड विशेषे श्व इति ज्ञानं न भवितुमर्हति। यदा कथं न भवितुमर्हति, यो हि जातिः सर्व व्यक्ति तत्र व्यासज्य वृत्ति धर्मेण तिष्ठति। यथा शतमिति व्यवहारः भवति, तो शतमिति व्यवहारे यदा शत संख्याकानि वस्तूनि भवन्ति तदा तत्र शतमिति व्यवहारः। चेत् एकं वस्तु तत्र न्यूनं भवेत् तदा शतमिति व्यवहारः न भवितुमर्हति, नवनवतिः इति व्यवहारः एव स्यात्। यावन्तः स्वपदवाच्य जीवाः वर्तन्ते तान् सर्वान् आहत्य स्वत्वजातिः तेषु तिष्ठति व्यासज्य वृत्ति धर्मेण। एकस्मिन् शूनि मृते तत्र सर्वत्वेन तेषाम् अन्येषां व्यवहाराभावात् तत्र स्वत्वजातेः ग्रहणो न भवितुमर्हति। यदा व्यासज्य वृत्ति धर्मत्वेन जातेः आश्रयणं व्यक्तिषु क्रियते तदा। यथा शतसंख्यकासु वस्तुषु एव शतम् इति व्यवहारः भवति, एकस्मिन् अपाये शतम् इति व्यवहारस्य अनुपत्तिः स्यात्। तत्र तु नवनवतिः इति व्यवहारः भवेत्, न तु शतम् इति व्यवहारः। तथापि यत्रापि तादृशी स्थितिः स्यात्। तथैव स्मारयति वार्तिककारः विनाशे प्रादुर्भावे च, एवं प्रादुर्भावे सति कश्चित् अन्यः समुत्पन्नः तत्रापि तस्य जातेः प्रयोगः न स्यात्। यतोहि तत्र उत्पन्नं द्रव्यं निर्गुणं तिष्ठति इति तत्र सिद्धान्तः वर्तते। तत्र जातेरपि व्यवहारः न भवति तस्मिन् समये यदा निर्गुणं तिष्ठति। तस्मिन् किन्तु तत्र सत्ता तु अस्ति एव। फलतः तत्रापि तत्र तस्याः जातेः ग्रहणं न भवितुमर्हति। व्यक्तिशः व्यक्तिवादिनां मते तथा भवितुमर्हति। एवमेव एकस्य वृद्धौ सत्यां तत्र शतमिति व्यवहारः नोत्पद्यते, तत्र एकशतमिति व्यवहारः भवेत्। व्यासज्य वृत्ति धर्मत्वेन यदा जातिः स्वीक्रियते इति तत्र विचारः। स्वमृतः इति स्वनाम लोके न प्रचरेत्। गौर्जातः इति सर्वं गोभूतम् अनवकाशं स्यात्। अनवकाशं नाम पदार्थान्तर प्रत्ययस्य अवकाशाभावात् अथवा सर्ववस्तु व्यापि गोत्वम् अत्र स्वीकरणीयं भवेत्। अन्यथा तत्र नायाति न च तत्रासीद् अस्ति पश्चान्न चांशवत् जहाति पूर्वं नाधारम् अहो व्यसन संततिः इति कस्यचित् आचार्यस्य वाक्यं वर्तते। अत्र दोषः पत्तिः स्यात्। नायाति न च तत्र आसीत् पश्चान् न च अंशवत्, तस्य आगमनं नास्ति, तस्य तत्र सत्ता नास्ति,
पश्चान अस्ति नयाति न च तत्र आसीत अस्ति तत्र तस्य भूतकाले भी सत्ता नास्ति वर्तमान काले भी सत्ता नास्ति न च अंशवत् पश्चात् प्रतीयते अंशवत् अपि न प्रतीयते जहाति पूर्वं नाधारं पूर्वम् आधारमपि न त्यजति अहो व्यसन संततिः एवं अत्रापि दोषापत्तिः स्यात् अपि च व्यक्त्यैव एकत्र सा व्यक्ता भेदा सर्वत्र गायति जातिर्दृश्येत सर्वत्र यदा व्यक्त्या एव एकत्र सा व्यक्ता एकस्मिन् तत्र एकस्यां व्यक्तौ चेत् सा व्यक्ता भवति तो अभेदा सर्वत्र गा स्यात् सर्वत्रैव तस्य ज्ञानं भवेन्नाम जातिः दृश्येत जातिः दर्शनमपि भवेत् सर्वत्र एवं सर्वेषु पदार्थेषु गो प्रत्यय प्रसंगः स्यात् इति एव विषयम् आदाय गौर जाति इति सर्वं गोभूतम् अनवकाशं स्यात् अर्थात् सर्वत्र गौरिति प्रतीतिः स्यात् किन्तु तथा नास्ति इति कृत्वा तत्र व्यक्तिः पदार्थः व्यक्तिवादिनः अपरमपि कथनं वर्तते अस्ति च वैरूप्यं वैरूप्यमपि दृश्यते अस्ति खल्व अपि वैरूप्यं गौश्च गौश्च खण्डो मुण्ड इति गौश्च गौश्च इति उच्यते अत्र वैरूप्यं वर्तते यतो हि एकस्यैव तत्र भेदस्य अभेदस्य भेदाभेदयोः विरुद्धयोः धर्मयोः तत्र उपादानं न भवितुमर्हति एकर्थ क्रियाकारित्वादि निमित्तेषु तत्र तादृशं ज्ञानं न भवति यदा व्यक्तिः पदार्थः तत्र भेदः भवति सर्वं भेदाधिष्ठानः समुच्चयः तत्र भवति गौश गौश इत्यत्र सामानस्य एकत्वेपि अत्र व्यक्तिशः द्वयोर्भेदात् अत्र गौश्च गौश्च खण्डो मुण्ड इति वाक्ये एकः गौः खण्डः अपरः मुण्डः इति तत्र भेद ज्ञानेन तादृशस्य ज्ञानं तत्र जायते तथैव यदा व्यक्तिशः ग्रहणं व्यक्तिवादी पक्षे भवति तदा विग्रहोऽपि न्याय्यः भवति गौश्च गौश्च इति गावौ गौश्च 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 इति गावः अर्थात् तत्र एकशेषस्य आवश्यकता भवति एवं च कृत्वा विग्रहः उपपन्नो भवति गौश्च गौश्च इति तस्मिन् विग्रहे सति तत्र एकशेषे अत्र पर्यायाणाम् इव तत्र सह प्रयोगो न स्यात् अत्र एकः शेषः स्यात् एकस्य प्रयोगः स्यात् अग्रे भाष्यकारः तत्र वार्तिककारः प्रतिपादयति व्यर्थेषु च मुक्त संशयम् व्यर्थेषु च मुक्त संशयम् भवति आकृतौ पदार्थे एकशेषो वक्तव्यः अतः व्यर्थेषु मुक्त संशयम् भवति अर्थात यद्व्यर्थम विजातीय व्यर्थेषु अर्थात विजातीय अनेकार्थ स्वरूप शब्देषु तत्र मुक्त संशय कथम आकृतौ वै पदार्थे एकशेषौ वक्तव्यः कुत्र वक्तव्यः यत्र स्वरूपाः शब्दाः भिन्नार्थकाः सन्ति जातौ पदार्थे यथा अक्षशब्दः एकः अक्षशब्दः देवनाक्षवाची एकः अक्षशब्दः गवाक्षवाची एकः अक्षशब्दः तत्र अक्षिवाची तो अत्र सर्वेते त्रयोपि अक्षशब्दाः तत्तज्जाति विशिष्टं व्यक्तिं
कथयन्ति। फलतः तत्र जातिदृष्ट्यापि तेषां नानात्वं वर्तते। फलतः अत्र अक्षाः इत्यत्रापि दोषः। एवं पादाः इत्यत्र पादशब्दस्य अनेके अर्थाः। तत्र पादपदेनापि अत्र अनेकेषां तादृशानां व्यवहाराणाम् अत्र विचारः करणीयः स्यात्। एवं माषाः इत्यत्रापि तथैव स्थितिर्वर्तते। अत्र जातिदृष्ट्या एतेषां भिन्नता, व्यक्तिदृष्ट्या भिन्नता, ये जातिवादिनः सन्ति तेषां मते तत्र तत्तदर्थ विशिष्टः यः शब्दः तन्निष्ठाया जातिः सा भिन्ना भिन्ना वर्तते। अतः अत्र समेषां परिज्ञानाय अत्र स्वरूपाणां त्रयाणामपि अक्षाणाम् एवं पादानाम् एवं माषाणां परिज्ञानं तत्र एकशेषः आवश्यकः भवति। एवं अत्र प्रतिपादितम्। अत्र यः जातिपक्षवादी सोऽपि स्वकीयं मतम् अत्र उपस्थापयति। किं कथयति सः? लिंगवचनसिद्धिः गुणस्य अनित्यत्वात्। अत्र लिंगवचनानि सिद्धानि भवन्ति। जातिपक्षमादाय लिंगकथनमपि सार्थकं भवति, वचनकथनमपि सार्थकं भवति। कथं भवति? गुणस्य अनित्यत्वात्। अनित्याः गुणाः अपायिनः उपायिनश्च ये गुणाः भवन्ति ते अनित्याः भवन्ति। यदा कदाचित् स्त्रीत्वयुक्तेन पिण्डेन आकृतिः व्यज्यते, कदाचित् पुंस्त्वेन युक्तेन पिण्डेन, कदाचित् नपुंसकत्वेन पिण्डेन आकृतिः व्यज्यते। तो एवं रीत्या अत्र लिंगं भिन्नं भिन्नं रीत्या तिष्ठति, सोऽपि अनित्यम्। एवं वचनमेव कदाचित् एकत्ववीक्षायाम् एकवचनं, कदाचित् द्वित्ववीक्षायां द्विवचनं, कदाचित् बहुत्ववीक्षायां बहुवचनं। तो लिंगवचन सिद्धिः गुणस्य अनित्यत्वात्। लिंगवचनानि सिद्धानि भवन्ति कुतः? गुणस्य अनित्यत्वात्। गुणस्य अनित्यत्वात्। अनित्या हि गुणाः। गुणाः अनित्याः भवन्ति। अपायिनः उपायिनश्च। तेषाम् अपायो भवति, तेषां योगोऽपि भवति। अब एतस्मिन् विषये भाष्यकारः अग्रे विचारयति। भवतु तथाकृत पक्षेपि अक्षाः पादाः माषाः इत्यादि स्वरूपमादाय स्वरूपाणां भिन्नार्थकानाम् एकशेषपरिकरणाय तत्र एकशेषः आरभ्यते कथनानुसार। किंतु अत्र गुणाः अनित्याः इति भवता उपादितम्। उदाहरणत्वेन जाति विषये निर्देशः भवदीय संजातः, तर्हि ये एते शुक्लादयः गुणाः सन्ति तेषां तत्र विचारः कीदृशः स्यात् इति प्रश्नः। ते हि गुणत्वेन प्रसिद्धाः। यतोहि तादृश तथा शुक्लः घटः, पीतः घटः, कृष्णः घटः, रक्तः घटः इति व्यवहारः भवति। एतेषु सर्वेषु शुक्लादीनां यत् भानमत्र प्रतीयते तेन ज्ञायते यद् गुणत्वेन प्रसिद्धाः इमे गुणाः ये सन्ति शुक्लादयः तेपि अनित्याः भवन्ति। अतएव तत्र पूर्वे भाष्यकारेण उक्तं गुणस्य अनित्यत्वात्। अनित्याः गुणाः अपायिनः उपायिनश्च इति प्रतिपादितम्।
किन्तु अत्र विचारः क्रियते नेत्या एते शुक्लादयः तत्र एवं न सन्ति, न शुक्लादयः भवन्तु न, किन्तु स्त्रीत्व पुंस्त्व नपुंसकलिङ्गत्व एतेषां यत् स्वरूपं तद् भिन्नतया वर्तते। अतः ते एवं अनित्याः न सन्ति। कथं? स्त्री पुंनपुंसकानि सत्त्वगुणाः, एते गुणाः स्त्रीत्वं पुंस्त्वं नपुंसकत्वं सत्त्वगुणाः सन्ति। एकत्वद्वित्व बहुत्वानि च, एकत्वद्वित्व बहुत्वानि एते धर्माः अपि तत्र सत्त्वगुणाः वर्तन्ते। किन्तु भवति किं? कदाचित् आकृतिः एकत्वेन युज्यते, कदाचित् कदाचित् द्वित्वेन, कदाचित् बहुत्वेन, कदाचित् स्त्रीत्वेन, कदाचित् पुंस्त्वेन, कदाचित् नपुंसकत्वेन। या आकृतिः वर्तते अर्थात् सादृशं यत् स्वरूपं भवति वस्तूनां, तत्र कीदृशं स्वरूपं भवति? स्त्री पुंनपुंसकानि सत्त्वगुणाः भवन्ति। एकत्वद्वित्व बहुत्वानि च तत्र सत्त्वगुणाः भवन्ति। कदाचित् आकृतिः एकत्वेन वियुज्यते, अर्थात् यत्र एकत्व कथनाय तस्याः आकृतिः शक्तिः स्वीक्रियते, आकृतेः शक्तिः स्वीक्रियते, तदा तत्र पुंस्त्वस्य भानं भवति। एवं यत्र तत्र स्त्रीत्वस्य विवक्षा भवति तदा स्त्रीर्थः प्रतीयते। यदा नपुंसकस्य अर्थस्य विवक्षा भवति तदा नपुंसकत्वं प्रतीयते। एवमेव एकत्वविवक्षायां, द्वित्वविवक्षायां, बहुत्वविवक्षायां तत्र एकवचनं द्विवचनं बहुवचनं च तत्र निष्पाद्यते। एवं अत्र विचारः भवति यत् आकृतिः एकत्वेन विवक्षा भवति, कदाचित् द्वित्वेन विवक्षिता भवति, कदाचित् बहुत्वेन विवक्षिता भवति, कदाचित् स्त्रीत्वेन विवक्षिता भवति, कदाचित् पुंस्त्वेन, कदाचित् नपुंसकत्वेन। एवं एतस्य विषये विचारः व्यक्तिवादिनः कृतः। तस्मिन् विषये कश्चन आक्षेपः भवति। कः आक्षेपः? भवेत् लिङ्गपरिहारः उत्पन्नः। भवतु न, वित्तं भवितुमर्हति, किन्तु लिङ्गस्य परिहारः अत्र सिद्धः वर्तते। वचनपरिहारस्तु नोत्पद्यते, वचनपरिहारः तत्र न भवितुमर्हति। यदा कदाचित् आकृतिः एकत्वेन विवक्षिता भवति, कदाचित् द्वित्वेन, कदाचित् बहुत्वेन एकाकृतिः इति प्रतिज्ञा हि एव प्रतिज्ञा एव हानिः स्यात्। का प्रतिज्ञा कृता वर्तते? यश्चास्य पक्षस्य उपादाने प्रयोजनम् एकशेषः न वक्तव्यः इति विषये अत्र कदाचित् बहुत्वेन एका आकृतिः न कथनीया इति एतादृशः तत्र विचारः समागतः। फलतः यदि कदाचित् आकृतिः एकत्वेन विवक्षिता भवति, कदाचित् द्वित्वेन विवक्षिता भवति, कदाचित् बहुत्वेन विवक्षा भवति, एवं यादृश्याः आकृतेः तत्र विवक्षा तादृशस्य एकवचनस्य, द्विवचनस्य, बहुवचनस्य, स्त्रीत्वस्य, पुंस्त्वस्य, नपुंसकस्य च प्रतीतिर्भवति। एवं अत्र एतादृशः विचारः सञ्जातः। अग्रेपि भूयान् विचारः वर्तते। तत्र आगामिनि दिने एतस्य विषये तत्र प्रतिपादनं भविष्यति। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।